अथ 34 सर्गः। तमप्रतिहतम् क्रुद्धम् प्रविष्टम् पुरुषर्षभम् सुग्रीवो लक्ष्मणम् दृष्ट्वा बभूव व्यथितेन्द्रियः। क्रुद्धम् निःश्वसमानन्तम् प्रदीप्तमिव तेजसा भ्रातुर्व्यसनसन्तप्तम् दृष्ट्वा दशरथात्मजम् उत्पपात हरिश्रेष्ठो हित्वा सौवर्णमासनम् महान् महेन्द्रस्य यथा स्वलङ्कृत इव ध्वजः उत्पतन्तमनोत्पेतूरुमा प्रभृतयस्त्रियः सुग्रीवम् गगने पूर्णम् चन्द्रम् तारागणा इव संरक्तनयनः श्रीमान् सञ्चचार कृताञ्जलिः बभूवावस्थितस्तत्र कल्पवृक्षो महानिव रुमाद्वितीयम् सुग्रीवम् नारी मध्यगतम् स्थितम् अब्रवील्लक्ष्मणः क्रुद्धः सतारम् शशिनम् यथा सत्त्वाभिजनसम्पन्नः सानुक्रोशो जितेन्द्रियः कृतज्ञः सत्यवादी च राजा लोके महीयते यस्तु राजा स्थितो धर्मे मित्राणामुपकारिणाम् मिथ्या प्रतिज्ञाम् कुरुते को नृशंसतरस्ततः शतमश्वानृते हन्ति सहस्रम् तु गवानृते आत्मानम् स्वजनम् हन्ति पुरुषः पुरुषानृते पूर्वम् कृतार्थो मित्राणाम् न तत्प्रतिकरोति यः कृतघ्नः सर्वभूतानाम् सवध्यः प्लवगेश्वर गीतोऽयम् ब्रह्मणा श्लोकः सर्वलोकनमस्कृतः दृष्ट्वा कृतघ्नम् क्रुद्धेन तन्निबोधप्लवङ्गमा गोघ्ने चैव सुरापे च चौरे भग्नव्रते तथा निष्कृतिर्विहिता सद्भिः कृतघ्नेनास्ति निष्कृतिः अनार्यस्त्वम् कृतघ्नश्च मिथ्यावादी च वानर पूर्वम् कृतार्थो रामस्य न तत्प्रतिकरोषि यत् ननु रामकृतार्थेन त्वया रामस्य वानर सीतायामार्गणे यत्नः कर्तव्यः कृतमिच्छता सत्त्वम् ग्राम्येषु भोगेषु सक्तो मिथ्या प्रतिश्रवः न त्वाम् रामो विजानीते सर्पम् मण्डूकराविणम् महाभागेन रामेण पापः करुणवेदिना हरीणाम् प्रापितो राज्यम् त्वम् दुरात्मा महात्मना कृतम् चेन्नातिजानीषे राघवस्य महात्मनः सद्यस्त्वम् निशितैर्बाणैर्हतो द्रक्ष्यसि वालिनम् न स सङ्कुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीवमावालिपथमन्वगाः नूनमिक्ष्वाकुवरस्य कार्मुकाच्छरांश्च तान् पश्यसि वज्रसन्निभान् ततः सुखम् नाम विषेवसे सुखी न रामकार्यम् मनसाप्यवेक्षसे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 34 सर्गः।